श्रीगणपत्याथर्वशीर्षां हरिः ॐ। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वां साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्याम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वां वाङ्मयस्त्वां चिन्मयः त्वमानन्दमयस्त्वां ब्रह्ममयः। त्वां सच्चिदानन्दाद्वितीयोऽसि, त्वां प्रत्यक्षं ब्रह्मासि, त्वां ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तु जायते, सर्वं जगदिदं त्वत्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रतीति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं वस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं स्वां शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूं। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितां तारेण ऋद्धाम् एतत्तौ मनुष्यरूपां। गकारः पूर्वरूपाम् अकारो मध्यमरूपाम् अनुस्वारश्चान्तरूपां बिन्दरुत्तररूपां। नादः सन्धानं संहिता सन्धिः सहसा गणेशविद्या गणकऋषिः। निश्चितगायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तां चतुर्हस्तां पाशमङ्कुशधारिणां रदं च वरदं हस्तैर्बिभ्राणां मूषकध्वजां रक्तां लम्बोदरं शूर्पा कर्णकं रक्तवाससां रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितां भक्तानुकम्पिनं देवं जगत्कारणमच्युतां। आविर्भूतां च सृष्टादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः। प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थौ शीर्षं योधीते स ब्रह्म भूयाय कल्पते, स सर्वतः सुखमेधते, स सर्वविघ्नैर्न बाध्यते, स पञ्चमहापापात् प्रमुच्यते, सायमधियानो दिवसकृतं पापं नाशयति, प्रातर्धियानो रात्रि कृतं पापं नाशयति, सायं प्रातः प्रयुञ्जानो अपापो भवति, सर्वत्र धियानो अपिघ्नो भवति, धर्मार्थकाममोक्षां च विन्दति। इदमथर्वशीर्षमशिष्याय न देयं
यो यदि मोहाद्दास्यति स्वपापीयान् भवति सहस्रावर्तनात् यं यं कमधीति तं तमनेन साधयेत् अनेन गणपतिभिषञ्चति सवाग्मी भवति चतुर्थ्यान् मनस्नन् जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात न विभेदि कदाचनेति यो दुर्वान् कुलेर्यजति स वैश्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साजसमिद्भिर्यजति स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग् सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद् भवति एवं वेद इत्युपनिषद। ओम शांतिः शांतिः शांतिः। श्री महागणपति कवचम्। ओम ओंकारो मे शिरः पातु श्रींकारः पातु भालकम् ह्रीं बीजं मे ललाटे व्यात् क्लीं बीजं भ्रूयुगं मम ग्लौं बीजं नेत्रयोः पातु गं बीजं पातु नासिकां गं बीजं मुखपद्मे व्यात् महासिद्धिफलप्रदं णकारो दन्तयोः पातु पकारो लम्बिकां मम तकारः पातु मे तालुर् यकार ओष्ठयोर्मम वकारः कण्ठदेशे व्यात् रकारश्चोपकण्ठके द्वितीयस्तु वकारो मे हृदयं पातु सर्वदा रकारस्तु द्वितीयो वै उभौ पार्श्वौ सदा मम दकार उदरे पातु सकारो नाभिमण्डले वरकारः पातु मे लिङ्गं जकारः पातु गुह्यके नकारः पातु मे जङ्घे मेकारो जानयोर्दयोः वकारः पातु मे गुल्फौ षकारः पादयोर्दयोः मकारास्तु सदा पातु दक्षपादाङ्गुलीषु च नकारस्तु सदा पातु वामपादाङ्गुलीषु च यकारो मे सदा पातु दक्षपादतले तथा स्वाकारो ब्रह्मरूपाख्यो वामपादतले तथा हाकारः सर्वदा पातु सर्वाङ्गे गणपः प्रभुः पूर्वे मां पातु श्रीरुद्रः श्रीं ह्रीं क्लीं फट् कलाधरः आग्नेयां मे सदा पातु ह्रीं श्रीं क्लीं लोकमोहना दक्षिणे श्रीयमः पातु क्रीं ह्रां ऐं ह्रीं ह्रसो नमः नैऋते नृतिः पातु आं ह्रीं क्रों क्रों नमो नमः पश्चिमे वरुणः पातु श्रीं ह्रीं क्लीं फट् हलसो नमः वायुर्मे पातु वायव्ये ह्रूं ह्रीं श्रीं ह्रैं नमो नमः उत्तरे धनदः पातु श्रीं ह्रीं श्रीं ह्रीं धनेश्वरः ईशान्ये पातु मां देवो ह्रौं ह्रीं जुंसः सदाशिवः प्रपन्नपारिजाताय स्वाहा मां पातु ईश्वरः ऊर्ध्वं मे सर्वदा पातु गं ग्लौं क्लीं ह्सौः नमो नमः अनन्ताय नमः स्वाहा अधस्तादिशि रक्षतु पूर्वे मां गणपः पातु दक्षिणे क्षेत्रपालकः पश्चिमे पातु मां दुर्गा ऐं ह्रीं क्लीं चण्डिका शिवा उत्तरे वटुकः पातु ह्रीं वां वं वटुकः शिवः स्वाहा सर्वार्थसिद्धेश्च दायको विश्वनायकः पुनः पूर्वे च मां पातु श्रीमान् सितभैरवः
आग्नेयां पातु नो ह्रीं ह्रीं रं क्रों क्रों रुरुभैरवः दक्षिणे पातु मां क्रों क्रों ह्रैं ह्रैं मे चण्डभैरवः नैऋते पातु मां ह्रीं ह्रूं ह्रौं ह्रौं ह्रीं ह्रसो नमो नमः स्वाहा मे सर्वभूतात्मा पातु मां क्रोधभैरवः पश्चिमे ईश्वरः पातु क्लीं क्लीं उन्मत्तभैरवः वायव्ये पातु मां श्रीं क्लीं कपाली कमलेक्षणः उत्तरे पातु मां देवो ह्रीं ह्रीं भीषणभैरवः ईशान्ये पातु मां देवः क्लीं ह्रीं संहारभैरवः ऊर्ध्वं मे पातु देवेशः श्रीसम्मोहनभैरवः अधस्ताद् बटुकः पातु सर्वतः कालभैरवः इतीदं कवचं दिव्यं ब्रह्मविद्याकलेवरं गोपनीयं प्रयत्नेन यदिच्छेदात्मनः सुखं कवचस्य च दिव्यस्य सहस्रावर्तनान्नरः देवता दर्शनं सद्यो लभते न विचारणा। श्री गणपत्याथर्वशीर्षां हरि ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वां साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्याम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वां वाङ्मयस्त्वां चिन्मयः त्वमानन्दमयस्त्वां ब्रह्ममयः त्वां सच्चिदानन्दाद्वितीयोऽसि त्वां प्रत्यक्षं ब्रह्मासि त्वां ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रतीति त्वं भूमिरापो नलो नीलो नभः त्वां चत्वारि वाक्पदानि त्वां गुणत्रयातीतः त्वां वस्थात्रयातीतः त्वां देहत्रयातीतः त्वां कालत्रयातीतः त्वां मूलाधारि स्थितोऽसि नित्यां स्वां शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यां त्वां ब्रह्मा त्वां विष्णुस्त्वां रुद्रस्त्वां इन्द्रस्त्वां अग्निस्त्वां वायुस्त्वां सूर्यस्त्वां चन्द्रमास्त्वां ब्रह्म भूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितां तारेण रिद्धाम् एतत्तौ मनुष्यरूपां गकारः पूर्वरूपाम् अकारो मध्यमरूपाम् अनुस्वारशान्तरूपां बिन्दरुत्तररूपां नादः सन्धानां संहिता सन्धिः सहसा गणेशविद्या गणकऋषिः निश्चितगायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तां चतुर्हस्तां पाशमङ्कुशधारिणां रदं च वरदं हस्तैर्बिभ्राणां मूषकध्वजां रक्तां लम्बोदरं शूर्प कर्णकं रक्तवाससां
रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टादौ प्रकृतिः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थौ शीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानु दिवसकृतं पापं नाशयति प्रातर्धियानु रात्रि कृतं पापं नाशयति सायं प्रातः प्रयुञ्जानु अपापो भवति सर्वत्र धियानु अपिघ्नो भवति धर्मार्थकाममोक्षां च विन्दति इदमथर्वशीर्षमशिष्याय नदीयं यो यदि मोहाद्दास्यति स्वपापीयान् भवति सहस्रावर्तनात् यं यं कमधीति तं तमनेन साधयेत् अनेन गणपतिभिषञ्चति सवाग्मी भवति चतुर्थ्यां मनस्नं जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात न बिभेति कदाचनेति यो दुर्वान् कुलैर्यजति स वैश्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद् भवति एवं वेद इत्युपनिषद। ॐ शान्तिः शान्तिः शान्तिः। श्री महागणपति कवचम्। ॐ ओंकारो मे शिरः पातु श्रींकारः पातु भालकम् ह्रीं बीजं मे ललाटे व्यात् क्लीं बीजं भ्रूयुगं मम ग्लौं बीजं नेत्रयोः पातु गं बीजं पातु नासिकां गं बीजं मुखपद्मे व्यात् महासिद्धिफलप्रदं णकारो दन्तयोः पातु पकारो लम्बिकां मम तकारः पातु मे तालुर् यकार ओष्ठयोर्मम वकारः कण्ठदेशे व्यात् रकारश्चोपकण्ठके द्वितीयस्तु वकारो मे हृदयं पातु सर्वदा रकारस्तु द्वितीयो वै उभौ पार्श्वौ सदा मम दकार उदरे पातु सकारो नाभिमण्डले वरकारः पातु मे लिङ्गं जकारः पातु गुह्यके नकारः पातु मे जङ्घे मेकारो जानयोर्दयोः वकारः पातु मे गुल्फौ शकारः पादयोर्दयोः मकारास्तु सदा पातु दक्षपादाङ्गुलीषु च नकारस्तु सदा पातु वामपादाङ्गुलीषु च यकारो मे सदा पातु दक्षपादतले तथा स्वाकारो ब्रह्मरूपाख्यो वामपादतले तथा हाकारः सर्वदा पातु सर्वाङ्गे गणपः प्रभुः पूर्वे मां पातु श्रीरुद्रः श्रीं ह्रीं क्लीं फट् कलाधरः आग्नेयां मे सदा पातु ह्रीं श्रीं क्लीं लोकमोहना दक्षिणे श्रीयमः पातु
क्रीं ह्रां ऐं ह्रीं ह्रसौ नमः। नैऋते नृतिः पातु आं ह्रीं क्रों क्रों नमो नमः। पश्चिमे वरुणः पातु श्रीं ह्रीं क्लीं फट् ह्लसौ नमः। वायुर्मे पातु वायव्ये ह्रूं ह्रीं श्रीं ह्रैं नमो नमः। उत्तरे धनदः पातु श्रीं ह्रीं श्रीं ह्रीं धनेश्वरः। ईशान्ये पातु मां देवो ह्रौं ह्रीं जुं सः सदाशिवः। प्रपन्नपारिजाताय स्वाहा मां पातु ईश्वरः। ऊर्ध्वं मे सर्वदा पातु गं ग्लौं क्लीं ह्सौ नमो नमः। अनन्ताय नमः स्वाहा। अधस्तादिशि रक्षतु। पूर्वे मां गणपः पातु दक्षिणे क्षेत्रपालकः। पश्चिमे पातु मां दुर्गा ऐं ह्रीं क्लीं चण्डिका शिवा। उत्तरे वटुकः पातु ह्रीं वां वं वटुकः शिवः। स्वाहा सर्वार्थसिद्धिश्च दायको विश्वनायकः। पुनः पूर्वे च मां पातु श्रीमान् सितभैरवः। आग्नेयां पातु नो ह्रीं ह्रीं रं क्रों क्रों रुरुभैरवः। दक्षिणे पातु मां क्रों क्रों ह्रैं ह्रैं मे चण्डभैरवः। नैऋते पातु मां ह्रीं ह्रूं ह्रौं ह्रौं ह्रीं ह्रसौ नमो नमः। स्वाहा मे सर्वभूतात्मा पातु मां क्रोधभैरवः। पश्चिमे ईश्वरः पातु क्लीं क्लीं उन्मत्तभैरवः। वायव्ये पातु मां श्रीं क्लीं कपाली कमलेक्षणः। उत्तरे पातु मां देवो ह्रीं ह्रीं भीषणभैरवः। ईशान्ये पातु मां देवः क्लीं ह्रीं संहारभैरवः। ऊर्ध्वं मे पातु देवेशः श्रीसम्मोहनभैरवः। अधस्ताद् वटुकः पातु सर्वतः कालभैरवः। इतीदं कवचं दिव्यं ब्रह्मविद्याकलेवरं। गोपनीयं प्रयत्नेन यदिच्छेदात्मनः सुखं। कवचस्य च दिव्यस्य सहस्रावर्तनान्नरः। देवता दर्शनं सद्यो लभते न विचारणा। श्रीगणपत्यथर्वशीर्षां हरिः ॐ। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वां साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्याम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात्। सर्वतो मां पाहि पाहि समन्तात्। त्वां वाङ्मयस्त्वां चिन्मयः त्वमानन्दमयस्त्वां ब्रह्ममयः। त्वां सच्चिदानन्दाद्वितीयोऽसि। त्वां प्रत्यक्षं ब्रह्मासि। त्वां ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तु जायते। सर्वं जगदिदं त्वत्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रतीति। त्वं भूमिरापो नलो नीलो नभः। त्वां चत्वारि वाक्पदानि। त्वां गुणत्रयातीतः। त्वां वस्थात्रयातीतः। त्वां देहत्रयातीतः। त्वां कालत्रयातीतः। त्वां मूलाधारस्थितोऽसि नित्यां। स्वां शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यां।
त्वां ब्रह्मा त्वां विष्णुस्त्वां रुद्रस्त्वां इन्द्रस्त्वां अग्निस्त्वां वायुस्त्वां सूर्यस्त्वां चन्द्रमास्त्वां ब्रह्म भूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितां तारेण रिद्धाम् एतत्तौ मनुष्यरूपां गकारः पूर्वरूपाम् अकारो मध्यमरूपाम् अनुस्वारश्चान्तरूपां बिन्दरुत्तररूपां नादः सन्धानां संहिता सन्धिः सहसा गणेश विद्या गणकऋषिः निश्चितगायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तां चतुर्हस्तां पाशमङ्कुशधारिणां रदां च वरदां हस्तैर्बिभ्राणां मूषकध्वजां रक्तां लम्बोदरं शूर्पा कर्णकं रक्तवाससां रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितां भक्तानुकम्पिनं देवं जगत्कारणमच्युताम् आविर्भूतां च सृष्टादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थौ शीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानु दिवस्कृतं पापं नाशयति प्रातर्धियानु रात्रि कृतं पापं नाशयति सायं प्रातः प्रयुञ्जानु अपापो भवति सर्वत्र धियानु अपिघ्नो भवति धर्मार्थकाममोक्षां च विन्दति इदमथर्वशीर्षमशिष्याय नदीयां यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कमधीति तं तमनेन साधयेत् अनेन गणपतिभिषञ्चति स वाग्मी भवति चतुर्थ्यान् मनस्नं जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न विभेदि कदाचनेति यो दुर्वान् कुलैर्यजति स वैश्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद् भवति एवं वेद इत्युपनिषद। ॐ शान्तिः शान्तिः शान्तिः। श्री महागणपति कवचम्। ॐ ओंकारो मे शिरः पातु श्रींकारः पातु भालकम् ह्रीं बीजं मे ललाटे व्यात् क्लीं बीजं भ्रूयुगं मम ग्लौं बीजं नेत्रयोः पातु गं बीजं पातु नासिकां गं बीजं मुखपद्मे व्यात् महासिद्धिफलप्रदं णकारो दन्तयोः पातु पकारो लम्बिकां मम तकारः पातु मे तालुर् यकार ओष्ठयोर्मम
वकारः कण्ठदेशे व्यात् रकारश्चोपकण्ठके द्वितीयस्तु वकारो मे हृदयं पातु सर्वदा रकारस्तु द्वितीयो वै उभौ पार्श्वौ सदा मम दकार उदरे पातु सकारो नाभिमण्डले वरकारः पातु मे लिङ्गं जकारः पातु गुह्यके नकारः पातु मे जङ्घे मेकारो जानयोर्दयोः वकारः पातु मे गुल्फौ षकारः पादयोर्दयोः मकारास्तु सदा पातु दक्षपादाङ्गुलीषु च नकारस्तु सदा पातु वामपादाङ्गुलीषु च यकारो मे सदा पातु दक्षपादतले तथा श्वाकारो ब्रह्मरूपाख्यो वामपादतले तथा हाकारः सर्वदा पातु सर्वाङ्गे गणपः प्रभुः पूर्वे मां पातु श्रीरुद्रः श्रीं ह्रीं क्लीं फट् कलाधरः आग्नेयां मे सदा पातु ह्रीं श्रीं क्लीं लोकमोहना दक्षिणे श्रीयमः पातु क्रीं ह्रां ऐं ह्रीं ह्रसो नमः नैऋते नृतिः पातु आं ह्रीं क्रों क्रों नमो नमः पश्चिमे वरुणः पातु श्रीं ह्रीं क्लीं फट् हलसो नमः वायुर्मे पातु वायव्ये ह्रूं ह्रीं श्रीं ह्रैं नमो नमः उत्तरे धनदः पातु श्रीं ह्रीं श्रीं ह्रीं धनेश्वरः ईशान्ये पातु मां देवो ह्रौं ह्रीं जुंसः सदाशिवः प्रपन्नपारिजाताय स्वाहा मां पातु ईश्वरः ऊर्ध्वं मे सर्वदा पातु गं ग्लौं क्लीं ह्सौः नमो नमः अनन्ताय नमः स्वाहा अधस्तादिशि रक्षतु पूर्वे मां गणपः पातु दक्षिणे क्षेत्रपालकः पश्चिमे पातु मां दुर्गा ऐं ह्रीं क्लीं चण्डिका शिवा उत्तरे वटुकः पातु ह्रीं वां वं वटुकः शिवः स्वाहा सर्वार्थसिद्धिश्च दायको विश्वनायकः पुनः पूर्वे च मां पातु श्रीमान् सितभैरवः आग्नेयां पातु नो ह्रीं ह्रीं रं क्रों क्रों रुरुभैरवः दक्षिणे पातु मां क्रों क्रों ह्रैं ह्रैं मे चण्डभैरवः नैऋते पातु मां ह्रीं ह्रूं ह्रौं ह्रौं ह्रीं ह्रसो नमो नमः स्वाहा मे सर्वभूतात्मा पातु मां क्रोधभैरवः पश्चिमे ईश्वरः पातु क्लीं क्लीं उन्मत्तभैरवः वायव्ये पातु मां श्रीं क्लीं कपाली कमलेक्षणः उत्तरे पातु मां देवो ह्रीं ह्रीं भीषणभैरवः ईशान्ये पातु मां देवः क्लीं ह्रीं संहारभैरवः ऊर्ध्वं मे पातु पुदेवेशः श्रीसम्मोहनभैरवः अधस्ताद् वटुकः पातु सर्वतः कालभैरवः इतीदं कवचं दिव्यं ब्रह्मविद्याकलेवरं गोपनीयं प्रयत्नेन यदिच्छेदात्मनः सुखं कवचस्य च दिव्यस्य सहस्रावर्तनान्नरः देवता दर्शनं सद्यो लभते न विचारणा श्रीगणपत्याथर्वशीर्षां हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वां साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्याम् औपश्चात्तात्
पुरस्तात् उत्तरात् दक्षिणात् चोर्ध्वात् अवाधरात् सर्वतो मां पाहि पाहि समन्तात् त्वां वाङ्मयस्त्वां चिन्मयः त्वमानन्दमयस्त्वां ब्रह्ममयः त्वां सच्चिदानन्दाद्वितीयोऽसि त्वां प्रत्यक्षां ब्रह्मासि त्वां ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रतीति त्वां भूमिरापो नलो नीलो नभः त्वां चत्वारि वाक्पदानि त्वां गुणत्रयातीतः त्वां वस्थात्रयातीतः त्वां देहत्रयातीतः त्वां कालत्रयातीतः त्वां मूलाधारिस्थितोऽसि नित्यां स्वां शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यां त्वां ब्रह्मा त्वां विष्णुस्त्वां रुद्रस्त्वां इन्द्रस्त्वां अग्निस्त्वां वायुस्त्वां सूर्यस्त्वां चन्द्रमास्त्वां ब्रह्म भूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितां तारेण रिद्धाम् एतत्तौ मनुष्यरूपां गकारः पूर्वरूपाम् अकारो मध्यमरूपाम् अनुस्वारशान्तरूपां बिन्दरुत्तररूपां नादः सन्धानां संहिता सन्धिः सहसा गणेशविद्या गणकऋषिः निश्चितगायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तां चतुर्हस्तां पाशमङ्कुशधारिणां रदां च वरदां हस्तैर्बिभ्राणां मूषकध्वजां रक्तां लम्बोदरं शूर्पा कर्णकं रक्तवाससां रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितां भक्तानुकम्पिनं देवं जगत्कारणमच्युताम् आविर्भूतां च सृष्टादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतदर्थौ शीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रि कृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्र धियानो अपिघ्नो भवति धर्मार्थकाममोक्षां च विन्दति इदमथर्वशीर्षमशिष्याय नदीयां यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कमधीति तं तमनेन साधयेत् अनेन गणपतिभिषञ्चति स वाग्मी भवति चतुर्थ्यान् मनस्नं जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यां ब्रह्माद्यावरणं विद्यात् न विभेदि कदाचनेति यो दुर्वान् कुलैर्यजति स वैश्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्
यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमा सन्निधौ वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते। सा सर्वविद् भवति सा सर्वविद् भवति एवं वेद इत्युपनिषद। ओम शांति शांति शांति। श्री महागणपति कवचम्। ओम ओंकारो मे शिरः पातु श्रींकारः पातु भालकम्। ह्रीं बीजं मे ललाटे व्यात् क्लीं बीजं भ्रूयुगं मम। ग्लौं बीजं नेत्रयोः पातु गं बीजं पातु नासिकाम्। गं बीजं मुखपद्मे व्यात् महासिद्धिफलप्रदम्। णकारो दन्तयोः पातु पकारो लम्बिकां मम। तकारः पातु मे तालुर्यकार ओष्ठयोर्मम। वकारः कण्ठदेशे व्यात् रकारस्योपकण्ठके। द्वितीयस्तु वकारो मे हृदयं पातु सर्वदा। रकारस्तु द्वितीयो वै उभौ पार्श्वौ सदा मम। दकार उदरे पातु सकारो नाभिमण्डले। वरकारः पातु मे लिङ्गं जकारः पातु गुह्यके। नकारः पातु मे जङ्घे मेकारो जानयोर्दयोः। वकारः पातु मे गुल्फौ शकारः पादयोर्दयोः। मकारास्तु सदा पातु दक्षपादाङ्गुलीषु च। नकारस्तु सदा पातु वामपादाङ्गुलीषु च। यकारो मे सदा पातु दक्षपादतले तथा। श्वाकारो ब्रह्मरूपाख्यो वामपादतले तथा। हाकारः सर्वदा पातु सर्वाङ्गे गणपः प्रभुः। पूर्वे मां पातु श्रीरुद्रः श्रीं ह्रीं क्लीं फट् कलाधरः। आग्नेयां मे सदा पातु ह्रीं श्रीं क्लीं लोकमोहना। दक्षिणे श्रीयमः पातु क्रीं ह्रां ऐं ह्रीं ह्रसो नमः। नैऋते नृतिः पातु आं ह्रीं क्रों क्रों नमो नमः। पश्चिमे वरुणः पातु श्रीं ह्रीं क्लीं फट् हलसो नमः। वायुर्मे पातु वायव्ये ह्रूं ह्रीं श्रीं ह्रैं नमो नमः। उत्तरे धनदः पातु श्रीं ह्रीं श्रीं ह्रीं धनेश्वरः। ईशान्ये पातु मां देवो ह्रौं ह्रीं जुं सः सदाशिवः। प्रपन्नपारिजाताय स्वाहा मां पातु ईश्वरः। ऊर्ध्वं मे सर्वदा पातु गं ग्लौं क्लीं ह्सौ नमो नमः। अनन्ताय नमः स्वाहा। अधस्तादिशि रक्षतु। पूर्वे मां गणपः पातु दक्षिणे क्षेत्रपालकः। पश्चिमे पातु मां दुर्गा ऐं ह्रीं क्लीं चण्डिका शिवा। उत्तरे वटुकः पातु ह्रीं वां वं वटुकः शिवः। स्वाहा सर्वार्थसिद्धिश्च दायको विश्वनायकः। पुनः पूर्वे च मां पातु श्रीमान् सितभैरवः। आग्नेयां पातु नो ह्रीं ह्रीं रं क्रों क्रों रुरुभैरवः। दक्षिणे पातु मां क्रों क्रों ह्रैं ह्रैं मे चण्डभैरवः। नैऋते पातु मां ह्रीं ह्रूं ह्रौं ह्रौं ह्रीं ह्रसो नमो नमः। स्वाहा मे सर्वभूतात्मा पातु मां क्रोधभैरवः। पश्चिमे ईश्वरः पातु क्लीं क्लीं उन्मत्तभैरवः। वायव्ये पातु मां श्रीं क्लीं कपालीकमलेक्षणः। उत्तरे पातु मां देवो ह्रीं ह्रीं भीषणभैरवः। ईशान्ये पातु मां देवः क्लीं ह्रीं संहारभैरवः। ऊर्ध्वं मे पातु देवेशः श्रीसम्मोहनभैरवः।
अधस्ताद्बटुकः पातु सर्वतः कालभैरवः। इतीदं कवचं दिव्यं ब्रह्मविद्याकलेवरं गोपनीयं प्रयत्नेन यदिच्छेदात्मनः सुखं। कवचस्य च दिव्यस्य सहस्रावर्तनान्नरः देवता दर्शनं सद्यो लभते न विचारणा।